नमस्कारः। वार्तावल्याः नूतने अस्मिन् अंके भवतां सर्वेषां भूयो भूयः स्वागतम्। अहमस्मि ज्योतिः। अहं चास्मि गवीषद्विवेदी। ज्योतिः, रम्यमस्ति मानवीयजीवनं। सत्यं, परं रमणीये अस्मिन् जीवने यदा काश्चन बाधकप्रवृत्तयः आविर्भवन्ति तदा जीवनं दुष्करं जायते। सत्यमेव उक्तं त्वया। शास्त्रकारैः अपि मुख्यतया सप्तविधाः बाधकप्रवृत्तयो निरूप्यन्ते, यथा च अस्मिन् सुभाषितेऽपि वर्ण्यते। ईर्ष्या, लोभो, मदः, प्रीतिः, क्रोधो, भीतिश्च साहसम्, प्रवृत्तिच्छिद्रहेतूनि, कार्ये सप्तबुधा जगुः। ईर्ष्या, लोभ, अभिमान, अयोग्य व्यक्ति से मित्रता, क्रोध, भय और दुस्साहस, ये 7 प्रवृत्तियां इस संसार में किसी भी कार्य के संपादन में बाधा और हानि पहुंचाती हैं, ऐसा बुद्धिमान जनों का कहना है। Wise say one who is afflicted with these 7 traits, envy, greed, arrogance, friendship with the undeserved, anger, fear, and overconfidence can never produce good results. वस्तुतस्तु इमाः बाधकप्रवृत्तयः, तथापि दृढनिश्चयेन तावत् अनुसृताः इमाः एव वार्तारूपेणापि परिणमन्ते। प्रधानमंत्री नरेंद्र मोदी हनोई नगरे वियतनामस्य प्रधानमन्त्रिणा गुयेन शुआनेन सह द्विपक्षीयां प्रतिनिधिमण्डलस्तरीयां वार्तां व्यदधात्। द्वयोर्देशयोर्मध्ये 12 सहमतिपत्राण्यपि हस्ताक्षरितानि। ततः परं 15 शताब्दीकस्य मन्दिरस्य दर्शनं, बौद्धभिक्षुकैः सह मेलनं च विधाय प्रधानमन्त्रिणा मोदिना सन्दिष्टं यत् एकत्र अन्यराष्ट्रैः वियतनामे युद्धविभीषिका आनीता, अपरत्र भारतेन बुद्धस्य शान्तिसन्देशः प्रसारितः। भारतीयान्तरिक्षानुसन्धानसङ्घटनेन श्रीहरिकोटातः वायुप्रणोदनप्रणाली सफलतया परीक्षिता। एतत् सम्बद्धा प्रक्षेपणी वायुमण्डलीय ऑक्सीजन वायुविशेषेण अन्तरिक्षे प्रथमवारं सक्रिया भविष्यति। ध्येयं यत् स्क्रैम जेट यन्त्रविकासस्य दिशि प्रथमोऽयं प्रयोगः सफलः। विदेशमन्त्री सुषमा स्वराजः अमेरिकायाः विदेशमन्त्री जॉन केरीश्च संयुक्तपत्रकारपरिषदं सम्बोधितवन्तौ। सुषमा स्वराजवर्यया पाकिस्तानम् अधिक्षिपन्त्या प्रोक्तं यत् न केनापि राष्ट्रेण आतङ्कवादविषये नीतीनां द्वैधीकरणम् अनुसर्तव्यम्। ब्रिक्स चलच्चित्रमहोत्सवः नवदिल्ल्याम् आयोज्यते। अत्र ब्राजील, रूस, चीन, भारत, दक्षिणाफ्रीकाणां केषाञ्चित् विशिष्टचलच्चित्राणां प्रदर्शनं विधीयते। एतद्देशीय चलच्चित्रोद्योगसम्बद्धेभ्यो जनेभ्यः समायोजनमिदं पारस्परिक चलच्चित्र संस्कृति व्यञ्जनादिक्षेत्रीय विविधसम्भावनाः समाकलयति। उत्कोच भ्रष्टाचारात्यारोपैः दिल्ल्याः आम आदमी पार्टी प्रशासनं स्वीयवरिष्ठमन्त्रिणं सन्दीपकुमारं विरुध्य अवाप्त दुराचरणदृश्यसामग्र्या पुनरपि प्रपीडितम्। मुख्यमन्त्रिणा अरविन्द केजरीवालेन असौ पदभारात् विमुक्तीकृतः। बलूचिस्तानस्य स्वातन्त्र्यम् उद्दिश्य पाकिस्तान विरोधि प्रदर्शनं समेधते। बलूचिस्तानमतिरिच्य जर्मनी, ब्रिटेनादिनैकक्षेत्रेष्वपि जनसभासमनुष्ठानेन पाकिस्तानं विरुध्य प्रदर्शनं प्रवर्तते एव। रियो ओलंपिक्स महोत्सवे भारतीय गौरव प्रख्यापकेभ्यः विशिष्ट क्रीडकेभ्यः PV सिन्धु, साक्षी मलिक, दीपा कर्मकार, जीतू रायेभ्यः राजीव गांधी खेलरत्न पुरस्कारः राष्ट्रपतिना प्रदत्तः। 6 प्रशिक्षकेभ्यः द्रोणाचार्य पुरस्कारः, 15 क्रीडापटुभ्यः अर्जुन पुरस्कारः, 6 ध्यानचंद पुरस्कारोऽपि तेनात्रावसरे उपाहृतः। ऑस्ट्रेलियायाः सिडनी नगरे द स्कूल ऑफ वैदिक साइंस इत्यत्र श्रीमद्भगवद्गीतापाठस्य स्पर्धैका समायोजिता, यत्र नैके छात्राः प्रतिभागिनः आसन्। ऑस्ट्रेलियायाः विशिष्टोऽयं विद्यालयः संस्कृतभाषायाः प्रचाराय प्रसाराय च विशेषेण सक्रियः। संस्कृतदिवसावसरम् अभिलक्ष्य कम्बोडियायाः रॉयल नॉम्पेन् विश्वविद्यालये विशिष्टकार्यक्रमः समनुष्ठितः। कार्यक्रमेऽस्मिन् छात्रैः शिक्षकैश्च सोत्साहं प्रतिभागो गृहीतः। नातिचिरमेव वाइजेड इत्याख्यं मराठी चलच्चित्रं प्रदर्शितम् अभूत्, यत्र अभिज्ञानशाकुन्तलं विषयीभूतं। प्रादेशिकेऽपि चलच्चित्रेऽस्मिन् प्रियकरशब्दपूर्वकं केतकी माटे गांवकर स्वरसंयुतं सुमधुरं संस्कृतगीतमेकं समुपन्यस्तं वर्तते।
प्राविधिकदृशा एकगेहत्वम् आपद्यमानेऽस्मिन् विश्वकुटुम्बे नानाविधभाषाणां वाङ्मयस्य अन्योन्यभाषासु अनुवादप्रवृत्तिः भूयो भूयः लोकप्रियताम् आवहति। तत्रापि गीतानाम् अनुवादस्तु अधिकतरः लोकप्रियः। जानामि, अस्मदीया गीतानुवादस्पर्धापि तत्र अन्यतमप्रयासरूपिणी। दर्शकाः असमराज्यीयं सुख्यातसङ्गीतज्ञं भूपेन हजारिकावर्यं को न जानाति। तस्यैव लोकगीतानाम् अनुवादकार्ये संलग्नः अस्ति सुप्रसिद्धः असमीया भाषिको गायकः रंजन बेसबरुआ। वार्तावल्याः च सौभाग्यवशात् अयमेव महाजनः अद्य उपस्थितोऽस्ति अस्माभिः सह संवादार्थम्। नमस्कारः रंजन महोदयः। अस्माकं वार्तावली कार्यक्रमे भवतः स्वागतम्। असमीया भाषिकगीतानां संस्कृतानुवादाय भवता किं कारणम् अनुभूतम्? एकं स्पष्टं कारणं यत् खलु अहम् एकः शिक्षकः, तत् पश्यति गायकः। यदा विद्यालये छात्रान् पाठयामः संस्कृतं, तदा मया अनुभूतं यत् एकस्य शिक्षणमाध्यमस्य मम प्रयोजनमस्ति। तत् खलु सङ्गीतम् एव भवितुमर्हति। सङ्गीतं मम अतीव रुचिः अस्ति। तदा हि मया चिन्त्यते ते खलु संस्कृतं शृण्वन्तु, जानन्तु, वदन्तु, तत् हि सङ्गीतादेव सङ्गीतमाध्यमेनैव कर्तुं शक्यते। सर्वलोकेषु रम्यं हि भारतमस्मदीयं मदीयं, सर्वलोकेषु रम्यं हि भारतमस्मदीयं मदीयं, सर्वलोकेषु रम्यम्। यदा भवता प्रथमवारम् एषः प्रयासः कृतः, तदा लोकानां प्राथमिकी प्रतिक्रिया कीदृशी आसीत्? लोकानां प्राथमिकी प्रतिक्रिया इयमेव आसीत्, अयं बालकः, अयं युवकः किं कर्तुम् इच्छति? सः खलु असमीयसङ्गीतं विकृतं करोति किम्? तत्पश्चादेव जनाः खलु शनैः शनैः जानन्ति यत् सः खलु असमीयसङ्गीतम् अभिनवरूपेण लोकानां समक्षं दर्शयति। गुरोः रवीन्द्रनाथ ठाकुरस्य कवेः इक्बालस्य चापि काव्यकृतयः भवता अनुदिताः? मया कतिपयानि गीतानि अनुदितानि। तन्मध्ये ठाकुरमहाशयस्य যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলে অতি প্রসিদ্ধম গীতম। यदि त्वत् आह्वाने विनायाति कोऽपि एक चलहि तदा एक चलहि तदा एक सरहि। यदि त्वत् आह्वाने विनायाति कोऽपि एक चलहि। इदं मान्यते यत् भूपेनदा वर्यस्य गीतानि संस्कृतनिष्ठानि भवन्ति। तादृशं किमपि गीतं श्राव्यताम्? असमीयगीतानां मध्ये भूपेनदावर्यस्य असमीयगीतानां मध्ये कतिपयानां गीतानां मध्ये संस्कृतस्य उपादानं मिलति एव। तन्मध्ये एकं गीतं श्रावयामि, तद्धि स्नेहे आमार हत श्रावणर धाराहार बृष्टिर प्लावनाने यौवनवशनया रिक्तकुलं पूर्णयति तुन्मत्तदुयं प्रेमवहति मे श्रावणानां धारासारवृष्टिः प्लवनशतम्। भूपेन हजारिकावर्यस्य प्रसिद्धगीतम्, इदं प्रसिद्धं गीतं दिल हुम हुम करे। अस्य गानस्य सङ्गीतम् आश्रित्य यत् खलु देशभक्तिगीतम् असमीयं प्रसिद्धमस्ति, तदेव गायामः। हृद हुम हुम करे दीर्णं
शघनन्धकारे किरणं कुतहं शोये सुखं वरं मरणं त्वदर्था हृद्हुं हुंकारे दीर्णं शघनान्धकारे किरणं कुतहं शोये सुखं वरं मरणं त्वदर्था। धन्यवादः रञ्जन महोदयः। नमो नमः। संवादश्चायं समाप्यते भवतः गीतपुरस्सरमेव। विस्तीर्ण पाररे असंख्य जनरे हाहाकार শুনি নিঃশব্দে নীরবে বুঢ়ালুই তুমি বুঢ়ালুই বোৱা কিয় विस्तीर्ण प्रतिरे अशंख नृकृते विस्तीर्ण प्रतिरे अशंख नृकृते हाहाकारे अपि निशब्दं स्पृहं लोहित्य कथं लोहित्य वहशनिशम् नैतिकतां प्रस्खलितां मानवतां च अधोगतां प्रेक्ष्यापि निर्लज्जं प्रवाह कथम् विस्तीर्ण प्रतिरे अशंख नृकृते हाहाकारे अपि निशब्दं स्पृहं लोहित्या कथं लोहित्या वहशनिशम् ज्ञानहीने अक्षररहिते लक्ष्यमाणे च निरन्नजने मौनं च कुतस्तन् निद्रुहिणे सहस्रवर्षै ऐतियुदीरितै सहस्रवर्षै ऐतियुदीरितै च मन्त्रैर्पुनः पङ्गुमनवं सुसंग्रामिकं सर्वाग्रगमं करोषि न किमर्थम्। संस्कृत गीतानां माधुरी रंजन बेसबरुआ स्वरैः वर्धते तराम्। मन्येऽहम् इमां माधुरीमेव अनुभवितुं सकलजनैः संस्कृतं शिक्षणीयं। तर्हि आयान्तु भवन्तः वार्तावल्याः शिक्षणक्रमे। नमस्कारः। अद्य पुनः वार्तावल्याः संस्कृत शिक्षण क्रमे भवतां भवतीनां च हार्दं स्वागतं। प्रथमं तावत् पुनरावृत्तिः। अद्य शनिवासरः, श्वः रविवासरः, परश्वः कः वासरः? सोमवासरः। अद्य शनिवासरः, ह्यः शुक्रवासरः, परह्यः कः वासरः? गुरुवासरः, प्रपरह्यः कः वासरः? बुधवासरः। भो दर्शका भवन्तः अपि वदन्तु, अद्य दूरदर्शने वार्तावली। कस्मिन् वार्तावली? दूरदर्शने वार्तावली। शरीरं शरीरे, दूरदर्शनं दूरदर्शने। मम शरीरे हस्तः अस्ति, हस्ते अङ्गुली अस्ति, अङ्गुल्यां नखः अस्ति, अङ्गुल्यां नखः अस्ति। आधारः, यत्र आधारः भवति तत्र अधिकरणं भवति। शरीरं शरीरे, शरीरे हस्तः अस्ति। भवती आगच्छतु। एषा छात्रा, छात्रायाः शीर्षम्, अस्याः शीर्षे केशाः सन्ति। कस्मिन् केशाः सन्ति? शीर्षे केशाः सन्ति। कक्षायां छात्राः सन्ति। कस्यां छात्राः सन्ति? कक्षायां छात्राः सन्ति। बहु समीचीनम्। अत्र आगच्छतु। एषा इशिता, एषा इशिता। इशितायाः
हस्ते घटिका अस्ति। घट्यां सूचिका अस्ति। कस्यां सूचिका अस्ति? घट्यां सूचिका अस्ति। बहु समीचीनं, गच्छतु भवती अत्र आगच्छतु। कविताया नासिकायाम् आभूषणम् अस्ति। नासिकायां बहु समीचीनं, गच्छतु। भवान् अत्र आगच्छतु। रत्नस्य हस्ते लेखन्यां मसि। लेखन्यां मसि। कस्यां मसि? लेखन्यां मसि। चषके जलम। कस्मिन् जलम? चषके जलम। कस्मिन् फलम? वृक्षे फलम। स्वतंत्रता दिवसः अगस्त मासस्य 15 दिनांके। कति दिनांके? 15 दिनांके। बहु सम्यक्। वार्तावली शनिवासरे 7:30 आगच्छति। रविवासरे 12:30 आगच्छति। कति वादने? 12:30 आगच्छति। मम निवासः दिल्लीनगरे अस्ति। मम निवासः दिल्लीनगरस्य पहाड़गञ्जे अस्ति। अत्र आगच्छतु। भवतः निवासः कुत्र अस्ति? मम निवासः गाजियाबादस्य ब्रिड्ज् विहारे अस्ति। बहु शोभनं। बहु दर्शकाः भवन्तः अपि वदन्तु, भवतां निवासः कुत्र अस्ति? अस्माकं निवासः दिल्लीनगरे अस्ति। केषाञ्चित् पहाड़गञ्जे, केषाञ्चित् करोलबागे, केषाञ्चित् वसन्तविहारे, एवमेव। अधुना अहं शब्दान् दर्शयामि। भवन्तः शब्दे अधिकरणकारकं योजयतु। मयङ्कः मयङ्के। शेखरः शेखरे। पूजा पूजायां। बालिका बालिकायां। प्रीतिः प्रीत्यां। नदी नद्यां। प्राची प्राच्यां। प्राच्यां सद्गुणाः सन्ति। नद्यां जलम् अस्ति। मयि सद्गुणाः सन्ति। मयि सद्गुणाः सन्ति। भवति सद्गुणाः सन्ति। भवति। भवान् भवति। यथा मयि तथैव भवति। यथा रत्ने तथैव भवति। भवति विद्या अस्ति। वार्तावल्यां संस्कृत कक्षा चलति। वार्तावल्यां संस्कृत कक्षा चलति। बहु शोभनम्। अधुना एकं गीतम्। मनुष्ये बुद्धि बुद्धो ज्ञानम्। मनुष्ये बुद्धि बुद्धो ज्ञानम्। लता कानने फलं लतायां। लता कानने फलं लतायां। क्षेत्रे वृक्षः वृक्षे शाखा। क्षेत्रे वृक्षा वृक्षे शाखा। भूमौ स्तम्भः स्तम्भे काकाः। भूमौ स्तम्भः स्तम्भे काकाः। गगने भानुः भानो तेजः। गगने भानो तेजः। पृथिव्यां जीवः जीवे प्राणाः। पृथिव्यां जीवा जीवे प्राणाः। नद्यां वेगः वेगे सलिलम्। नद्यां वेगः वेगे सलिलम्। कुट्यां मुनिः मुनो सद्ज्ञानम्। कुट्यां मुनिः मुनो सद्ज्ञानम्। मनुष्ये बुद्धि बुद्धो ज्ञानम्। मनुष्ये बुद्धि बुद्धौ ज्ञानम्। बहु सम्यक्। अधुना सम्पन्ना इयं कक्षा। आगामि सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। नमस्कारः। अद्यतन शिक्षणे तु अधिकरणकारकं शिक्षितं। पश्य, वार्तावल्यां शिक्षणं, वार्तावल्यां स्पर्धागीतं, वार्तावल्यामेव अलमलं स्पर्धागीतोल्लेखः एव पर्याप्तः। अहं तु तत्रैव मोहासक्तः। मोहासक्ति। साम्प्रतिकं स्पर्धागीतमपि एतद् विषयकमेव। तस्य च अद्य निर्णयः अपि घोषयिष्यते। ये मोह मोह के धागे तेरी उंगलियों से जा उलझे, कोई टोह टोह ना लागे, किस तरह गिर है सुलझे। निर्णय विषये उत्कण्ठा मे विवर्धते। कोनु विजयम् अधिगच्छति? वदामि। दर्शकाः, भवतामपि उत्कण्ठया अलम्। अद्य तु स्पर्धायां विजिता अस्ति महाराष्ट्रे ठाणे नगरात् राजेन्द्र भावे वर्येण। इमे मोह मोहतन्तवः तव अङ्गुलीभिः सह लग्नाः। इमे मोह मोहतन्तवः तव अङ्गुलीभिः सह लग्नाः। अन्विष्यते न किञ्चिद् यत्
कथमयं ग्रन्थिर्विमुञ्चेत् रोम रोमैकतन्त्रीयम् रोम रोमैकतन्त्रीयं यानीरदेषु निर्गता इमे मोहतन्तवः तव अङ्गुलीभिः सह लग्नाः अन्विष्यते न किञ्चित् यत् कथमयं ग्रन्थिर्विमुञ्चेत् त्वमसि किञ्चित् वातुलस्त्वं मामवृणो त्वमसि किञ्चित् वातुलस्त्वं मामवृणो कथं त्वया अकथितमखिलं श्रुतं त्वमसि किञ्चित् वातुलस्त्वं मामवृणो त्वं दिनसमा रात्रिस्त्वहं माया हि मिलावः सन्ध्येव इमे मोहतन्तवः तव अङ्गुलीभिः सह लग्नाः अन्विष्यते न किञ्चित् यत् कथमयं ग्रन्थिर्विमुञ्चेत् वर्धापनानि भावे महोदय श्रुति मधुरमस्ति गीतमिदं सत्यम् अस्मदीयम् आगामी स्पर्धा गीतमपि एवमेव भवतां मधुरानुवादान् अपेक्षते अस्य गीतस्य गेयतानुकूलमौलिकानुवादः भवद्भिः सेप्टेम्बर् मासस्य 12 दिनं यावत् अस्मभ्यं प्रेषणीयः। निर्णयश्च तदनु 17 दिनाङ्के घोषयिष्यते। सज्जी भवन्तु भवन्तः, वयं चापि प्रतीक्षामहे। एवमेव भवतां दर्शकानां पत्राणि अपि अस्मत्कृते उत्साहदायीनि सिद्ध्यन्ति। अस्मिन् सप्ताहे जम्मूतः पुरुषोत्तम मगोत्रा मुरली मनोहर जोशी वर्यस्य साक्षात्कारं श्लाघितवान्। संस्कृतशिक्षणे गीतम् अतिशोभते। धन्यवादः महोदय। डॉक्टर हरेकृष्ण मेहरः लिखति यत् सम्माननीय सांसदस्य डॉक्टर मुरली मनोहर जोशिनः साक्षात्कारः अभिनन्दनीयः आसीत्। संस्कृतगतान् विविध वैज्ञानिक सिद्धान्त विषयान् समेषाम् अवगतये क्रमशः प्रसारयन्तु। धन्यवादः महोदय। सम्प्रति च सम्प्राप्ताः वयं वार्तावल्याः अद्यतनाङ्कस्य अन्तिमं पदक्रमम्। अचिरमेव गणेशोत्सवः समायाति। एषः मङ्गलमूर्तिः गणपतिः भवद्भ्यः सर्वेभ्यः मङ्गलम् आतनोतु। एतदेव सम्प्रार्थ्य विरमामो वयं, नमामो वयं, यामो वयं। नमो नमः। यदेवं प्रमात्तं मन आदौ नास्ति स्म यदेवं प्रमात्तं मन आदौ नास्ति स्म पत्राणि तु यथा प्राप्नुवन् यथा नवमिकं सङ्केतं यदेवं प्रमात्तं मन आदौ नास्ति स्म विजनाः पन्थान नयने निमील्य यान्तौ प्राप्तौ तु कुत्राप्यहेतुकम् इमे मोहतन्तवः तव अङ्गुलीभिः सह लग्नाः
अन्विष्यते न किञ्चित् यत् कथमयं ग्रन्थिर्विमुञ्चेत्